जाता अनुवीरयध्वमिन्द्रकुं सखायो रसकुम्भध्वम् वरविज्ञायस्तविरप्रवीरः सहस्वानुवाजी सहमान उग्रः अभिवीरो अभिसत्त्वा सहोजा चैत्रमिन्द्ररथमाविष्टकोविदो अभिगोत्राणि सहसा गाहमानो दायो वीरशतमन्युरिन्द्रः दुश्यवनप्रगणासाडयुध्यो सात्पुंसेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः प्रयेतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्वग्रे इन्द्रस्य वृष्णो वर्णस्य राज्ञः आदित्यानां मरुतानुं शर्ध उग्रम् महामनसां भुवनस्यवानां घोषो देवानां जयतामुदस्तात् अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकं याविषवस्ताजयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा अवगाहनेषु उद्धर्षयमखवन्नायुधान्युत्सत्त्वनां मामकानां महागुंसि उद्धृत्रहन् वाजिनान्युद्रथानां जयतामेतु घोषः उपप्रेतजयता नरस्थिरावः सन्तु बाहवः इन्द्रो वः शर्म यच्छत्वना दृश्या यथा सथा अवसृष्टा परापदशरव्ये ब्रह्मसंशिता गच्छामित्रान् प्रविशमैषान् कञ्चनोच्छिषः कर्माणि ते कर्मभिश्चादयामि सोमस्त्वाकाजामृतेनाभिवस्ताम् पुरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः यत्र बाणाः सम्पदन्ति कुमाराणि शिखा इव इन्द्रो नस्तत्र वृत्रः विश्वाः शर्म यच्छतु या जाता कोशतयो देवेभ्यः श्रीयुगं पुरा मन्दानि बभ्रूणामहगुंशगन्धामानि सप्त च शतम्भो अम्बधामानि सहस्रमुतभोरुहः तथा शतक्रत्वो यूयमिमं मे अगधं कृता पुष्पावदे प्रसूवदे कलिनीरफलाहुता अश्वाइव सजित्तरेर्निरुधः पारहिष्णवः ओषधेरिति मातरस्तद्वो देवी नृपब्रुवे प्रभागुंसि विघ्नकेरितरतश्चादयमानाः अश्वत्थेवो निषदनं पर्णेवो वसतिः कृता गोपा जयत्किला सतयत्सनवच पूरुषम् यदहं वाजयन्निमा ओषधीवहस्तादधे आत्मा यक्ष्मस्य नश्यति पुरा जीवगृहो यथा यदोषधयः सङ्गच्छन्ते राजानः सविता विवा विप्रस्तुच्यते भिषग्रक्षोहामीव शाकनः विष्णुर्नामो माता यूयद्दुस्तसंकृतिः सरापदत्रिः स्तनयतामेति निष्कृता अन्यावो अन्याभवत्वन्यान्यस्या उपावता ताः सर्वा ओषधयः संविधाना इदं मे प्रावतावचः उच्छुष्मावोषधीनां गावो गोष्ठादिवेरते ध्वनगुंसविष्यन्तीनामात्मानन्दवपूरुषा अधिविश्वात् परिष्ठास्तेनैव प्रजमक्रमुः ओषधयः प्राचुच्यमुर्यत्किञ्च तनुवाकुं नमः यास्त आवस्थुरात्मानय्यादिषुः परुः परुः तास्ते यक्ष्मं विवाहन्तामुग्रो मध्यमशीरिव साकं यक्ष्मप्रपदश्येनेन विधिविनः साकं वातस्य घ्राज्या साकन्नस्य निहाकया अश्वावतीमुं सोमवतीमूर्जयन्ते मुदोजसम् आवेत्सि सर्वा ओषधीरस्मा अरिष्टदातये याः परिणीर्याः फला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुंहसा या ओषधयः सोमराज्ञे प्रविष्टा पृथिवीमनो तासां त्वमस्युत्तमा प्रणो जीवातवे सुवा अववदन्ति ओषधयः परि यञ्जीवमश्नवामहेन सरिष्याति पूरुषः याश्चेदमुपशृण्वन्ति याश्च दूरं परागताः इह सङ्गत्यताः सर्वा अस्मै सन्धत्त
देशजम् मागो रिषत्फलिताय स्मयसाहकनाभिमः ओषधयः सम्वदन्ते सोमेन साराज्ञाः यस्मै करोति ब्राह्मणस्त्वमुराजन् पारयामसि ॐ सद्यो दीक्षयन्ति दीक्षयन्ति सद्यः सद्यः सोमं क्रीडन्ति पुण्डरस्रजां प्रयच्छति यच्छति दशभिर्वत्सदरैः दशभिरिति दशाभिः वत्सदरैः सोमं क्रीणाति दशपेयो भवति दशपेय इति दशापेयः भवति शतं ब्राह्मणाः पिबन्ति सप्तदशं सप्तदशमिति सप्तादशं स्तोत्रं भवति प्राकाशावत्वर्गवे ददाति स्रजमुद्गात्रे ऋत्वम् इत्युद्गात्रे ऋत्वं होत्रेश्वम् अश्वं प्रस्तोत्रप्रदहर्तृभ्यां प्रस्तोत्रप्रदहर्तृभ्यामिति प्रस्तोत्रप्रदहर्तृभ्यां द्वादशमष्टोहिर्ब्रह्मणे वशां मैत्रावृणाय ऋषभं मैत्रावृणाय ऋषभं ब्राह्मणार्षगुंसिने वाससी नेष्टापोतृभ्यां वाससी नेष्टापोतृभ्यां स्तूरी नेष्टापोतृभ्यामिति नेष्टापोतृभ्यां स्तूरी यवाचितमच्छावाकाय यवाचितमिति यवाचितम् अच्छावाकाय अनड्वाः अग्नीथे भार्गवः अग्नीथ इत्यग्नीथे भार्गवो होता भवति श्रायन्तीयं वारवन्तीयमग्निष्टोमसामं वारवन्तीयमिति वारावन्तीयम् अग्निष्टोमसामं सारस्वती अग्निष्टोमसाममित्यग्निष्टोमासामं सारस्वतीरपः गृह्णाति करोति रूपाणि जुहोति रूपे रेवे नागं समर्थयति तस्यावबोधाय कर्णमाच मेदिनेरन्ते ते सरस्वती प्रेयसमहि विश्रुत्येतानि ते अग्नये नामानि सुकृतं मा देवेषु मा सुकृतं मा देवेषु सुकृतमिति सुकृतं मा देवेषु मा देवेषु ब्रूतात् देवेषु मा देवेषु ब्रूतात् देवेषु ब्रूतात् देवेषु ब्रूतादिति ब्रूतात् देवेषु ब्रूतादिति ब्रूतादिति देवेभ्यो इति ब्रूतादिति देवेभ्यः इति देवेभ्यो इति देवेभ्य एवेव देवेभ्य इति देवेभ्य एव देवेभ्य एवेव देवेभ्यो एवेन मेनमेव देवेभ्यो एवेनं एवेन मेनमा वेदेति वेदयत्येन मेनमा वेदेति आवेदेति वेदयत्यावेदयत्यन्मनु वेदयत्यावेदयत्यनु वेदयत्यन्मनु वेदेति वेदयत्यन्वेन मेनमनु वेदेति वेदयत्यन्वेनम् अन्वेनं देवायेन मन्वेनं देवाः एनं देवायेन मेनं देवा बुध्यन्ते देवायेन मेनं देवा बुध्यन्ते देवा बुध्यन्ते इति बुध्यन्ते श्रियमेवावृन्धे शीतेवादे पुनर्निवेद्याः क्षेमो वै राष्ट्रस्य शीतो वातः क्षेममेवावृन्धे प्रवस्य सोऽविवाहमाप्नोति य एवं वेदाथो देवताभ्य एव यज्ञे संविदं दधाति तस्मादिदमन्योन्यस्मै ददाति ॐ यो ब्राह्मणो वै सर्वा देवताः सर्वाधिरेवैनं देवताभिरुद्धरति यावदेवै देवतास्ताः सर्वा वेदविधि ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवे नमस्कुर्यान्नाश्रीरङ्गीर्तये देवा एव देवता प्रीणाति पर्याप्यानन्तरायाय सर्वस्तोमोऽग्रात्र उत्तमः भवति सर्वस्याप्यै सर्वस्य नित्यै सर्वमेव तेनाप्नोति सर्वं शतञ्जीव शरदो वर्धमानैक्यविनिगमो भवति शतमेनावर्धयन्ति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमानं भवति शतायुः पुरुषश्रेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति Yeah.
నాన్న మీరు కూడా రెండు అక్షరాలు బాగుంది నాన్న భలే మాకు కూడా మా మధ్య గారు జమల ప్రాణం చేస్తారు ఆయన అయ్యా ఇంట్లో వాళ్ళమేండి అయ్యా మేము అసలు మా ఇంట్లో అమ్మాయి వాడే ఈ నవదీపం అసలు మేము రాత్రి కూడా మా అమ్మాయి కోసం వచ్చాం వాళ్ళ నాన్న వాళ్ళ అమ్మగారు కన్నా మా పాఠశాలకు వస్తుంది మా పిల్లలు వద్దు నాన్న నువ్వు మా అమ్మాయి మా అమ్మాయి చదువుకుంటున్నాడు నాన్న మనందరం ఇంట్లో వాళ్ళం మనం ఎంచుకోకూడదు చక్కగా ఉండండి నాన్న మాకు మంచి ఇది వీడియో మా ఆడపడుచు గారు రిపేర్ గణపతి వైదికులు ఇచ్చారు అది మాకు చాలా ఆనందం అది పిల్ల చేసుకుంటాను అర్థం కాదు బాబా రాక ఎక్కడ మనం కాకపోతే ఆ రోజు అస్సలు ఇది కాదు మంచిగా ఉండండి మేము వస్తాం తప్పకుండా మేము కొత్తగూడ ఇంటికి అయితే ఆయన పలకరించాలి నాన్నగారిని ఆ కార్యాలయం చదివించడం అంటే ఇటువైపున కూర్చోండి ఇలా చాలా ఆనందపడ్డాం మంచి పేరు తెలిసిన వాళ్ళు